पञ्चनद्याः सरस्वतीमपि यन्ति सत्रोतता सरस्वती तु पञ्चधातो देशे भव सरितः ऊर्जमे सुनिता च मे पयश्च मे रसश्च मे मृदं च मे मधु च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे आतिथ्यं च मे यज्ञे कर्मन्ताम्मा चतुश्च मे श्रोच मे श्रोच मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विगुंसति च मे विगुंसति च मे चतुर्विगुंसति च मे चतुर्विगुंसति च मे ष्टाविगुंसति च मे ष्टाविगुंसति च मे द्वात्रिगुंस च मे द्वात्रिगुंस च मे कर्तृगुंस च मे कर्तृगुंस च मे चत्वारिगुंस च मे चत्वारिगुंस च मे चतुर्चत्वारिगुंस च मे चतुर्चत्वारिगुंस च मे ष्टाचत्वारिगुंस च मे येन कल्पन्ताम् भगवते सां सदाशिवाय नमः ततो प्रान्तेषु शोधकस्नानियम् गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम् भगवते भूतनाथाय श्रीवासेश्वराय नमः भगवते सांब सदाशिवाय एकलिङ्गाय हिमलिङ्गाय नमः।